ॐ यस्य निःश्वासं वेद यो वेदेभ्योऽखिलं जगत् तमहं निर्महं वन्दे विद्यातीर्थमहेश्वरं। नमो नमः। अद्य वयं ऋग्वेदस्य द्वितीयमण्डलस्य प्रथम सूक्तं पठामः। अस्य सूक्ते अग्निदेवताः तथा च अस्मिन् सूक्ते षोडश ऋचाः सन्ति। अस्य सूक्तस्य द्रष्टा गतसमदर्शिः तथा च अस्मिन् सूक्ते जगति छन्दः। सूक्तस्य प्रथममन्त्रः पठामः। मन्त्रमस्ति हरिः ॐ त्वमग्ने द्युभिस्त्वमासु शिक्षणिस्त्वमध्वमश्मनस्परि त्वं वनेभ्यमोखधीभ्यस्त्वं नृणान्नृपते जायसे शुचिः। पुनः पठामः। त्वमग्ने द्युभिस्त्वमासु शिक्षणिस्त्वमध्वमश्मनस्परि त्वं वनेभ्यमोखधीभ्यस्त्वं नृणान् नृपते जायसे शुचिः। अस्य पदपाठ अस्ति त्वम् अग्ने द्युभिः त्वम् आसु सुक्षणिः त्वम् अतभ्यः त्वम् अश्मनः परि त्वं वनेभ्यः त्वम् ओखधीभ्यः त्वं नृणां नृपते जायसे शुचिः। अस्य भाष्यं पठामः। भाष्ये अस्ति हे अग्ने अग्रणीत्वादिगुण विशिष्ट। अग्ने इत्युक्ते अग्रणी। हे नृणां नृणाम् इत्युक्ते नृपते। नृपते इत्युक्ते नृणां मनुष्याणां मध्ये ये नराः यष्टाराः सन्ति तेषां विशेषेण या पालयति सा अग्नि। तस्य का संज्ञा? नृपते इति संज्ञा। यद्वा उभाभ्यां पादाभ्यां बहुत्वं नित्यस्वामित्वं च प्रतिपद्यते सा अग्निः। सर्वेषामपि नराणां नित्यपालकः सा अग्निः। तादृश हे देव त्वं द्युभिः। द्युवि इत्युक्ते द्युलोके यागदिवसे निमित्तभूतैः जायसे। कथं? तो यागार्थं मथनेन उत्पद्यते सा अग्निः। यद्वा तादृशैर्दिवसैः सहितो जायते, अर्थात यागदिवसे मथनेन उत्पद्यते सा अग्निः। अग्रे भाष्यकारं कथ्यते तद्यागदिवसे प्रसिद्धं भवसि सा अग्निः यथा त्वम् आसु सुक्षणिः इत्यस्य को अर्थः? जायसे आसर्वतो दीप्यमानः भवसि सा अग्निः। यद्वा अस्य किम् अर्थः? आशु इत्युक्ते शीघ्रं, शुच इत्युक्ते दीप्तं सन संवेद्यते, अर्थात शीघ्रं यः प्रकटिष्यते सा अग्निः। आशुः शुचं शोकं सनोति ददाति शत्रुभ्यः दाहदीनाम् इति शुद्वलक्षणी, अर्थात शत्रूणां शोकं ददाति सा अग्निः। अस्माकं शत्रूणां शोकं ददाति सा अग्निः। तादृशो भवसि का अग्नि। एवं सर्वत्र प्रतिविशेषणं जायश इति योज्यम्। हे अग्ने त्वम् असद्भ्यः। असद्भ्यः इत्युक्ते वृष्टि उदकेभ्यः जायसे, अर्थात अग्ने यदा हविर् प्रदीयते तत्पश्चात् वृष्टि तथा च विद्युत् आदि प्राप्यते। कथं? तो अग्निः वृष्टि उदकेभ्यः विद्युत रूपेण वाडव रूपेण, वाडव इत्यस्य को अर्थः? समुद्र रूपेण वृष्टिम् इत्यादि करिष्यति। अश्मना इत्यस्य को अर्थः? अश्मना इत्युक्ते मेघात् पाषाणाद्वा परिजायसे। कः? अग्निः मेघात् पाषाणाद्वा परिजायसे सा अग्निः। यः अश्मनो अंतरग्निं जजानः इति मंत्रांतरे वर्णितमस्ति, अर्थात यः अश्मनः। अश्मनः इत्युक्ते
मेघवत् मेघवत् पाषाणाद्वा परिजायते सा अग्निः। त्वं वनेभ्य इत्यस्य को अर्थः? त्वं वनेभ्य इत्युक्ते त्वं वनेभ्यः इत्युक्ते वृक्षादिसमूहेभ्यः दावरूपेण अर्थात् वृक्षादिसमूहे सिञ्चनं करोति। त्वम् ओषधिभ्यः इत्युक्ते ओषधीनां मध्ये वैश्वानररूपेण त्वम् असि। तथा च एवं महानुभावस्त्वं, महानुभाव इत्युक्ते मथनेन उत्पन्नः स महान्, अतः सर्वात्मको भवसि हे अग्नि त्वं सर्वात्मको वसि। तथा च शुचिः, शुचि इत्युक्ते शुचिः शुचि इत्युक्ते शुद्धि, शुचियुक्तेन अस्ति। यद्वा शुचि इत्युक्ते आदित्य रूपं जायसे, अतः हे अग्नेः त्वम् अहं प्रार्थयामि। तृतीय मंत्र अस्ति तवाग्निहोत्रं तव पौत्रं मृत्वियं तव नेष्ट्रं मत्वग्निं धृतायतः तव प्रशास्त्रं मध्वरीयसी ब्रह्मा चासि गृहपतिश्च नोदमे। पुनः शृणोतु। तवाग्निहोत्रं तव पौत्रं मृत्वियं तव नेष्ट्रं त्वम् अग्निधृतायतः तव प्रशास्त्रं तव मध्वरीयसी ब्रह्मा चासि गृहपतिश्च नोदमे। अस्य पदपाठमस्ति तव अग्ने होत्रं तव पौत्रं पृथ्वीयं तव नेष्ट्रं त्वम् अग्नित ऋतयतः तव प्रशास्त्रं त्वम् अध्वरीयसि ब्रह्मा ब्रह्मा च असि गृहपतिः च नः दमे। अस्य भाष्यं किमस्ति? हे अग्ने होत्रं होतुः कर्म शस्त्रयाज्यादिलक्षणं यत् अस्ति तत् त्वम् असि। अर्थात होत्रादि शास्त्र निपुणं कः अस्ति? अग्नि अस्ति। तथा पोत्रं, पोत्रम् इत्युक्ते कर्मं यदस्ति तत् तस्य पोत्रमस्ति। यथा पृथ्वीयं प्राप्तकाल अर्जित्वं तावैव काले सः ऋत्विकस्य प्राप्नोति। नेष्टम् इत्युक्ते कः? नेष्टम् इत्युक्ते नेष्टुः कर्मं प्रस्थितयाज्यादिरूपं सः नेष्टुः कः अस्ति? अग्नि अस्ति। हे अग्ने त्वम् अग्निता अग्निध्रश्चमत्वेव अशि। अग्निरित्युक्ते अग्नेः पादनं करोति सा। तथा ऋतायतः इत्युक्ते कः? ऋत इत्युक्ते यज्ञ, यज्ञम् इच्छता तव एव प्रशास्त्रं यत् प्रशयस्तु मैत्रावरुणस्य कर्मं तत हे अग्ने त्वम् अध्वरि। अध्वरि इत्यस्य को अर्थः? अध्वरि इत्युक्ते अध्वरं यज्ञं कामयसे सः अग्निः। अध्वर्युरसि इत्युक्तं तस्य प्रयोगं कृतवान्। तथा च अध्वरि शब्दस्य किम् उत्पत्तिः? निरुक्तकारं गच्छते अध्वर्युर् अध्वरं कामयत। अध्वरम् इत्युक्ते अध्वर्युः, अध्वरं कामयत। अध्वर्युः कः कामयति? अध्वर्युः अध्वरं कामयति इति निरुक्ते यास्काचार्यम् उक्तवान्। तथा च ब्रह्म अर्थात् किं? ब्रह्म इत्युक्ते ब्रह्मा ब्राह्मणश्छन्दसापि सा ब्रह्मः। तथा नो दमे, दमे इत्युक्ते गृहे, अस्मत् गृहे गृहपतिरूपेण आसीत् कः? अग्नि। हे अग्ने तव कर्मं कर्मादिरूपेण त्वम् अस्मत् गृहे तिष्ठतु इति अस्मिन् मन्त्रे प्रार्थयति। तृतीय मन्त्रं पठामः। त्वमग्न इन्द्रो वृषभः सतामसि त्वं विष्णु उरुगायो नमस्यः त्वं ब्रह्मा रविर्ब्रह्मणस्पते त्वं विधर्तः सचसे पुरन्ध्याः। पुनः पठामः। त्वमग्न इन्द्रो वृषभः सतामसि त्वं विष्णु उरुगायो नमस्यः
त्वं ब्रह्मा रविर्ब्रह्मणस्पते त्वं विधर्ता सचसे पुरन्ध्याः। अस्य पदपाठं पश्यामः। त्वम् अग्ने इन्द्रः वृषभः सताम् असि त्वं विष्णुः उरुगायः नमस्यः। त्वं ब्रह्मा रविर्ब्रह्मणः पते त्वं विधर्तरिति विधर्तः सचसे पुरं ध्या। भाष्यं द्रक्ष्यामः। हे अग्ने त्वं यतः सतां वृषभः वर्षिता असि। अर्थात वृषभ इत्युक्ते इन्द्रस्य स्वरूपमसि। यद्वा शतां साधूनाम् इन्द्रः असि। कामनां वर्षितासि त्वं विष्णुः असि। यतः ऋगायः इत्युक्ते बहुभिर्गीयमानः नमस्य नमस्कार्यश्च भवसि। हे ब्रह्मणस्पते परिवृणस्य कर्मणो मंत्रस्य वा पालयितः। यतः त्वं रयि इत्युक्ते धननामा कस्केन रूपेण गवादिधन रूपेण अतः ब्रह्म असि। हे विधर्तः विविधकारक वैश्वानर रूपाग्ने पुरन्ध्या बहुप्रकारया बुद्धया सचसे सह वर्तते। इत्युक्ते वयं सर्वदा बुद्धिरूपेण त्वं स्तूयसे। अर्थात हम सब लोग जो है आपकी बुद्धि के द्वारा आपकी हम स्तुति करेंगे। तो इन मंत्रों में जो है अग्नि की स्तुति की जाती है।